सुवासिनीं सूर्यां हिरण्यमयी लक्ष्मीं जातवेदो महावः। ताव आवह जातवेदो लक्ष्मीमनभगामिनं यस्यां हिरण्यं प्रबुद्धं पादुदस्वारविन्दयः पुरुषाणाम्। ॐ महादेवीं च विद्महे विष्णुपदनं च धीमहि तन्नो लक्ष्मी प्रचोदयात्। यसूचि प्रयतो हृत्वा जुहुदानजामहं सुगतं पञ्चादशरसं च श्रीकामस्य ततं जपेत्। पद्मानने पद्मरूपे पद्माक्षे पद्मसम्भवे त्वं मा भजस्व पद्माक्षी येन सख्यलभाम्यहम्। अश्वदाये गोदाये धनदाय महाधनं धनं मे च सदां देवि सर्वकामं च देहि मे। पुत्रं पौत्रं धनं धन्यम् अस्तु सा जगवेरधं प्रजां भवसि मे माद आयुष्मन्दं करोतु माम्। चन्द्रं भवा लक्ष्मीमीशानं सृजवाश्रियं विश्वरं चन्द्रसूर्याग्निवर्णामं श्रियं लक्ष्मीपवश्रये। धनमग्ने धनं चन्द्रो धनं सूर्य धनो वस धनवेन्द्रो बृहस्पति वरुणो धनमस्नुते। वैनत्तेय सोमं पिबद सोमं पिबद वृत्रः धनस्य सोमिनं मह्यं धनं ददातु सोमिनः। न क्रतो न च वत्सर्जं न लोभो न सभामतिः भवन्ति कृतपुण्यानं भक्तानं च पदं सदा। आनन्दकरदवस्सैव चक्लित इति वस्रुतः हृदयस्य पुत्रां संशयं श्री एव देवता। या लक्ष्मी सिन्धुसम्मोदाभुततेन परोवसः पदमा विश्ववसुदेवी सदा नो च सदगृहम्। जस्रे शुचि जपे नित्यं जते सस्तं परायण तनित्यजातिपदवाक्षी सदा विष्णुम् इमं ध्रुवम्। वरसन्तु ते विभावरीतिवस्य च विद्यतिः रोषहन्तु समर्पीदानवग्रहं दिशच्य। हरि ओं तत्सदाम्। ॐ एकाक्षर महालक्ष्मी मन्त्रस्य भृगुऋषिः दिव्रुच्छन्दः श्रीदेवता मम सौद गृह प्रतिष्ठांग अज्य होमे विनियोगः। ॐ श्रीं स्वाहा महालक्ष्मी। ॐ श्रीं स्वाहा महालक्ष्मी। ॐ श्रीं ॐ विश्वकर्म मन्त्रस्य प्रजापति ऋषिः त्रिष्टुपछन्दः विश्वकर्म देवता विश्वकर्म होमे विनियोगः। ॐ विश्वकर्मण हविषाः वर्धनेन त्रादरवीन्द्रवक्रणं बद्धं तस्मै वेधसवन्तमन्तपुर्भ्यं रयवक्रं विहवो दधासतं वा स्वाहा।